श्री गणपती अथर्वशीर्ष. ओम श्री गणेशाय नमः. ओम भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरे रंगे सन्तुष्टवां सहस्तनूभिः, वेशेम देवहितं यदायुः. ओम स्वस्ति न इंद्रो वृद्धश्रवाः, स्वस्ति न पूषा विश्ववेदाः, स्वस्ति न तार्क्ष्यो अरिष्टनेमि, स्वस्ति न बृहस्पति ददार्तधातु. ओम शांती शांती शांती. ओम नमस्ते गणपते. त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वमेव साक्षात् आत्मासि नित्यं. ऋतं वच्मि सत्यं वच्मि, अवतमाम् अवक्ताराम् अवश्रोताराम् अवदाताराम् अवधाताराम् अवानुचानम् अवशिष्यम् अवपश्चातात् अवपुरस्तात् अव उत्तरातात् अवदक्षिणातात् अवचोद्रातात् अवाधरातात् सर्वतोमा पाहि पाहि समन्तात्. त्वं वाङ्मयचत्स्वं चिन्मय, त्वं आनन्दमयत्स्वं ब्रह्मामय, त्वं सच्चिदानन्दद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि. सर्वं जगदितं ततो जायते, सर्वं जगदितं त्वत्तिष्ठति, सर्वं जगदितं तयि लयमेष्यति, सर्वं जगदितं तयि प्रत्येति. त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणात्रयातीतः, त्वं अवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वं योगिना ध्यायन्ति नित्यं. त्वं ब्रह्मास्त्वं, त्वं विष्णुस्त्वं, त्वं रुद्रस्त्वं, इन्द्रस्त्वं, अग्निस्त्वं, वायुस्त्वं, सूर्यस्त्वं, चन्द्रमास्त्वं, ब्रह्मा भूगर्भ स्वरं गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वार परतर अर्धेन्दुलसितं तारेन्नरुद्धम्. एतत्तत्त्वं मनुष्यस्वरूपं, गकार पूर्वरूपम्, अकारो मध्यरूपम्, अनुच्चारान्तरूपं, बिन्दुर उत्तररूपं, नादः सन्धानं संहितासन्धिः. सैषा गणेशविद्या गणकऋषिः, निषु गायत्री छन्दः गणपतिदेवता. ओम गणपते नमः. एकदन्ताय विद्महे वक्रतुण्डाय धीमहि, तन्नो दन्ती प्रचोदयात्. एकदन्तं चतुर्हस्तं पाशं कुशधारिणं, रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं, रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं, रक्तगन्धानुलिप्तांग रक्तपुष्पे सुभूषितं, भक्तानुकम्पिनं देवं जगत्कारणम् अच्युतम्, आविर्भूतं च सृष्टयादो प्रकृते पुरुषात् परम्. एवं ध्यायति यो नित्यं स योगी योगिनां वरः. नमो व्रातपते, नमो गणपते, नमो प्रथमपते, नमस्तेस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः. गणपती बाप्पा मोरया, मंगलमूर्ती मोरया. ओम नमस्ते गणपते. त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वमेव साक्षात् आत्मासि नित्यं. ऋतं वच्मि सत्यं वच्मि, अवतमाम् अवक्ताराम् अवश्रोताराम् अवदाताराम् अवधाताराम् अवानुचानम् अवशिष्यम् अवपश्चातात् अवपुरस्तात् अव उत्तरातात् अवदक्षिणातात् अवचोद्रातात् अवाधरातात् सर्वतोमा पाहि पाहि समन्तात्. त्वं वाङ्मयचत्स्वं चिन्मय, त्वं आनन्दमयत्स्वं ब्रह्मामय, त्वं सच्चिदानन्दद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि. सर्वं जगदितं ततो जायते, सर्वं जगदितं त्वत्तिष्ठति, सर्वं जगदितं तयि लयमेष्यति, सर्वं जगदितं तयि प्रत्येति. त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणात्रयातीतः, त्वं अवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वं योगिना ध्यायन्ति नित्यं.
त्वं ब्रह्मास्त्वं त्वं विष्णुस्त्वं त्वं रुद्रस्त्वं इंद्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चंद्रमास्त्वं ब्रह्मा भूभर्व स्वरं गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वार परतर अर्धेन्दुलसितं तारेन्नरुद्धम् एतत्त्वं मनुष्यस्वरूपं गकार पूर्वरूपम् अकारो मध्यरूपम् अनुच्चारान्तरूपं बिन्दुर उत्तररूपं नादः संधानं संहिता संधिः सैषा गणेशविद्या गणकऋषिः निच्छ्रु गायत्री छन्दः गणपतिदेवता ओम गणपते नमः। एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशधारिणं रदं च वर्दं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तांग रक्तपुष्पे सुपूजितं भक्तानुकंपिनं देवं जगत्कारणम् अच्युतम् आविर्भूतं च सृष्टयादो प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपते नमो गणपते नमो प्रथमपते नमस्तेस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः। ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वमेव साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवतमाम् अवक्ताराम् अवश्रोताराम् अवदाताराम् अवधाताराम् अवानुचानम् अवशिष्यम् अवपश्चातात् अवपुरस्तात् अव उत्तरातात् अवदक्षिणातात् अवचोद्रातात् अवाधरातात् सर्वतोमा पाहि पाहि समन्तात्। त्वं वाङ्मयचत्स्वं चिन्मय त्वम् आनन्दमयत्स्वं ब्रह्मामय त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदितं ततो जायते सर्वं जगदितं तिष्ठति सर्वं जगदितं तयि लयमेष्यति सर्वं जगदितं तयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणात्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिना ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं त्वं विष्णुस्त्वं त्वं रुद्रस्त्वं इंद्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चंद्रमास्त्वं ब्रह्मा भूभर्व स्वरं गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वार परतर अर्धेन्दुलसितं तारेन्नरुद्धम् एतत्त्वं मनुष्यस्वरूपं गकार पूर्वरूपम् अकारो मध्यरूपम् अनुच्चारान्तरूपं बिन्दुर उत्तररूपं नादः संधानं संहिता संधिः सैषा गणेशविद्या गणकऋषिः निच्छ्रु गायत्री छन्दः गणपतिदेवता ओम गणपते नमः। एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशधारिणं रदं च वर्दं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तांग रक्तपुष्पे सुपूजितं भक्तानुकंपिनं देवं जगत्कारणम् अच्युतम् आविर्भूतं च सृष्टयादो प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपते नमो गणपते नमो प्रथमपते नमस्तेस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः। ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वमेव साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवतमाम् अवक्ताराम् अवश्रोताराम् अवदाताराम् अवधाताराम् अवानुचानम् अवशिष्यम् अवपश्चातात् अवपुरस्तात् अव उत्तरातात् अवदक्षिणातात्
अवचोद्रातात अवाधरातात सर्वतोमा पाहि पाहि समन्तात. त्वं वाङ्मयचत्स्वं चिन्मय त्वं आनन्दमयत्स्वं ब्रह्मामय त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि. सर्वं जगदिदं ततो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं तयि लयमेष्यति सर्वं जगदिदं तयि प्रत्येति. त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणात्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिना ध्यायन्ति नित्यं. त्वं ब्रह्मास्त्वं त्वं विष्णुस्त्वं त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मा भूभर्व स्वरं. गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वार परतर अर्धेन्दुलसितं तारेण रुद्धम् एतत्तत्त्वं मनुष्यस्वरूपं. गकार पूर्वरूपम् अकारो मध्यरूपम् अनुच्चारान्तरूपं बिन्दुर उत्तररूपं. नादः सन्धानं संहितासन्धिः सैषा गणेशविद्या गणकऋषिः. निच्छ्रु गायत्री छन्दः गणपतिदेवता. ओम गणपते नमः. एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्. एकदन्तं चतुर्हस्तं पाशं कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्ग रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणम् अच्युतम् आविर्भूतं च सृष्टयादो प्रकृते पुरुषात् परम्. एवं ध्यायति यो नित्यं स योगी योगिनां वरः. नमो व्रातपते नमो गणपते नमो प्रथमपते नमस्तेस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः. ओम नमस्ते गणपते. त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वमेव साक्षात् आत्मासि. नित्यं ऋतं वच्मि सत्यं वच्मि अवतमाम् अवक्ताराम् अवश्रोताराम् अवदाताराम् अवधाताराम् अवानुचानम् अवशिष्यम् अवपश्चातात् अवपुरस्तात् अव उत्तरातात् अवदक्षिणातात् अवचोद्रातात् अवाधरातात् सर्वतोमा पाहि पाहि समन्तात्. त्वं वाङ्मयचत्स्वं चिन्मय त्वं आनन्दमयत्स्वं ब्रह्मामय त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि. सर्वं जगदिदं ततो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं तयि लयमेष्यति सर्वं जगदिदं तयि प्रत्येति. त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणात्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिना ध्यायन्ति नित्यं. त्वं ब्रह्मास्त्वं त्वं विष्णुस्त्वं त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मा भूभर्व स्वरं. गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वार परतर अर्धेन्दुलसितं तारेण रुद्धम् एतत्तत्त्वं मनुष्यस्वरूपं. गकार पूर्वरूपम् अकारो मध्यरूपम् अनुच्चारान्तरूपं बिन्दुर उत्तररूपं. नादः सन्धानं संहितासन्धिः सैषा गणेशविद्या गणकऋषिः. निच्छ्रु गायत्री छन्दः गणपतिदेवता. ओम गणपते नमः. एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्. एकदन्तं चतुर्हस्तं पाशं कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्ग रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणम् अच्युतम्
आविर्भूतं च सृष्टयादो प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपते नमो गणपते नमो प्रथमपते नमस्तेस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः। ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वमेव साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवतमाम् अवक्ताराम् अवश्रोताराम् अवदाताराम् अवधाताराम् अवानुचानम् अवशिष्यम् अवपश्चातात् अवपुरस्तात् अव उत्तरातात् अवदक्षिणातात् अवचोद्रातात् अवाधरातात् सर्वतोमा पाहि पाहि समन्तात्। त्वं वाङ्मयचत्स्वं चिन्मय त्वं आनन्दमयत्स्वं ब्रह्मामय त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदितं ततो जायते सर्वं जगदितं तिष्ठति सर्वं जगदितं तयि लयमेष्यति सर्वं जगदितं तयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणात्रयातीतः त्वं अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिना ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं त्वं विष्णुस्त्वं त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मा भूभर्व स्वरं गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तत्त्वं मनुष्यस्वरूपं गकार पूर्वरूपम् अकारो मध्यरूपम् अनुच्चारान्तरूपं बिन्दुर उत्तररूपं नादः सन्धानं संहितासन्धिः सैषा गणेशविद्या गणकऋषिः निचृ गायत्री छन्दः गणपतिदेवता। ओम गणपते नमः। एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तांग रक्तपुष्पे सुपूजितं भक्तानुकंपिनं देवं जगत्कारणम् अच्युतम् आविर्भूतं च सृष्टयादो प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपते नमो गणपते नमो प्रथमपते नमस्तेस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः। ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वमेव साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवतमाम् अवक्ताराम् अवश्रोताराम् अवदाताराम् अवधाताराम् अवानुचानम् अवशिष्यम् अवपश्चातात् अवपुरस्तात् अव उत्तरातात् अवदक्षिणातात् अवचोद्रातात् अवाधरातात् सर्वतोमा पाहि पाहि समन्तात्। त्वं वाङ्मयचत्स्वं चिन्मय त्वं आनन्दमयत्स्वं ब्रह्मामय त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदितं ततो जायते सर्वं जगदितं तिष्ठति सर्वं जगदितं तयि लयमेष्यति सर्वं जगदितं तयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणात्रयातीतः त्वं अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिना ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं त्वं विष्णुस्त्वं त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मा भूभर्व स्वरं गणादिपूर्वमुच्चार्य
वर्णादि तदनन्तरम् अनुस्वार परतर अर्धेन्दुलसितं तारेण रुद्धम् एतत्त्वं मनुष्यस्वरूपं गकार पूर्वरूपम् अकारो मध्यरूपम् अनुच्चारान्तरूपं बिन्दुर उत्तररूपं नादः सन्धानं संहिता संधिः सैषा गणेशविद्या गणकऋषिः निच्छ्रु गायत्री छन्दः गणपतिदेवता ओम गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तांग रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणम् अच्युतम् आविर्भूतं च सृष्टयादो प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपते नमो गणपते नमो प्रथमपते नमस्तेस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः। ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वमेव साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवतमाम् अवक्ताराम् अवश्रोताराम् अवदाताराम् अवधाताराम् अवानुचानम् अवशिष्यम् अवपश्चातात् अवपुरस्तात् अव उत्तरातात् अवदक्षिणातात् अवचोद्रातात् अवाधरातात् सर्वतोमा पाहि पाहि समन्तात्। त्वं वाङ्मयचत्स्वं चिन्मय त्वं आनन्दमयत्स्वं ब्रह्मामय त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदितं ततो जायते सर्वं जगदितं तिष्ठति सर्वं जगदितं तयि लयमेष्यति सर्वं जगदितं तयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणात्रयातीतः त्वं अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिना ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं त्वं विष्णुस्त्वं त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मा भूगर्भ स्वरं गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वार परतर अर्धेन्दुलसितं तारेण रुद्धम् एतत्त्वं मनुष्यस्वरूपं गकार पूर्वरूपम् अकारो मध्यरूपम् अनुच्चारान्तरूपं बिन्दुर उत्तररूपं नादः सन्धानं संहिता संधिः सैषा गणेशविद्या गणकऋषिः निच्छ्रु गायत्री छन्दः गणपतिदेवता ओम गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तांग रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणम् अच्युतम् आविर्भूतं च सृष्टयादो प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपते नमो गणपते नमो प्रथमपते नमस्तेस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः। ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वमेव साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवतमाम् अवक्ताराम् अवश्रोताराम् अवदाताराम् अवधाताराम् अवानुचानम् अवशिष्यम् अवपश्चातात् अवपुरस्तात् अव उत्तरातात् अवदक्षिणातात् अवचोद्रातात् अवाधरातात् सर्वतोमा पाहि पाहि समन्तात्।
त्वं वाङ्मयचत्स्वं चिन्मय त्वम् आनन्दमयत्स्वं ब्रह्मामय त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं ततो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं तयि लयमेष्यति सर्वं जगदिदं तयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणात्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिना ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं त्वं विष्णुस्त्वं त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मा भूगर्भ स्वरं गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वार कर्तर अर्धेन्दुलसितं तारेन्नरुद्धम् एतत्तत्त्वं मनुष्यस्वरूपं गकार पूर्वरूपम् अकारो मध्यरूपम् अनुच्चारान्तरूपं बिन्दुर उत्तररूपं नादः सन्धानं संहितासन्धिः सैषा गणेशविद्या गणकऋषिः निच्छ्रु गायत्री छन्दः गणपतिदेवता ओम गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्ग रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणम् अच्युतम् आविर्भूतं च सृष्टयादो प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपते नमो गणपते नमो प्रथमपते नमस्तेस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वमेव साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवतमाम् अवक्ताराम् अवश्रोताराम् अवदाताराम् अवधाताराम् अवानुचानम् अवशिष्यम् अवपश्चातात् अवपुरस्तात् अव उत्तरातात् अवदक्षिणातात् अवचोद्रातात् अवाधरातात् सर्वतोमा पाहि पाहि समन्तात्। त्वं वाङ्मयचत्स्वं चिन्मय त्वम् आनन्दमयत्स्वं ब्रह्मामय त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं ततो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं तयि लयमेष्यति सर्वं जगदिदं तयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणात्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिना ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं त्वं विष्णुस्त्वं त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मा भूगर्भ स्वरं गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वार कर्तर अर्धेन्दुलसितं तारेन्नरुद्धम् एतत्तत्त्वं मनुष्यस्वरूपं गकार पूर्वरूपम् अकारो मध्यरूपम् अनुच्चारान्तरूपं बिन्दुर उत्तररूपं नादः सन्धानं संहितासन्धिः सैषा गणेशविद्या गणकऋषिः निच्छ्रु गायत्री छन्दः गणपतिदेवता ओम गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्ग रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणम् अच्युतम् आविर्भूतं च सृष्टयादो प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः।
नमो व्रातपते नमो गणपते नमो प्रथमपते नमस्तेस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वमेव साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवतमाम् अवक्ताराम् अवश्रोताराम् अवदाताराम् अवधाताराम् अवानुचानम् अवशिष्यम् अवपश्चातात् अवपुरस्तात् अव उत्तरातात् अवदक्षिणातात् अवचोद्रातात् अवाधरातात् सर्वतोमा पाहि पाहि समन्तात्। त्वं वाङ्मयचत्स्वं चिन्मय त्वं आनन्दमयत्स्वं ब्रह्मामय त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदितं ततो जायते सर्वं जगदितं तिष्ठति सर्वं जगदितं तयि लयमेष्यति सर्वं जगदितं तयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणात्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिना ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं त्वं विष्णुस्त्वं त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मा भूगर्भ स्वरं गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वार परतर अर्धेन्दुलसितं तारेन्नरुद्धम् एतत्त्वं मनुष्यस्वरूपं गकार पूर्वरूपम् अकारो मध्यरूपम् अनुच्चारान्तरूपं बिन्दुर उत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निचृ गायत्री छन्दः गणपतिदेवता। ओम गण गणपते नमः। एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तांग रक्तपुष्पे सुभूषितं भक्तानुकंपिनं देवं जगत्कारणम् अच्युतम् आविर्भूतं च सृष्टयादो प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपते नमो गणपते नमो प्रथमपते नमस्तेस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वमेव साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवतमाम् अवक्ताराम् अवश्रोताराम् अवदाताराम् अवधाताराम् अवानुचानम् अवशिष्यम् अवपश्चातात् अवपुरस्तात् अव उत्तरातात् अवदक्षिणातात् अवचोद्रातात् अवाधरातात् सर्वतोमा पाहि पाहि समन्तात्। त्वं वाङ्मयचत्स्वं चिन्मय त्वं आनन्दमयत्स्वं ब्रह्मामय त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदितं ततो जायते सर्वं जगदितं तिष्ठति सर्वं जगदितं तयि लयमेष्यति सर्वं जगदितं तयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणात्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिना ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं त्वं विष्णुस्त्वं त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मा भूगर्भ स्वरं गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वार परतर अर्धेन्दुलसितं
तारेन्नरुद्धम् एतत्त्वं मनुष्यस्वरूपं गकार पूर्वरूपम् अकारो मध्यरूपं अनुच्चारान्तरूपं बिन्दुर उत्तररूपं नादः सन्धानं संहिता संधिः सैषा गणेशविद्या गणकऋषिः निश्रु गायत्री छन्दः गणपतिदेवता ओम गण गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्ग रक्तपुष्पे सुभूषितं भक्तानुकम्पिनं देवं जगत्कारणम् अच्युतम् आविर्भूतं च सृष्टयादो प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपते नमो गणपते नमो प्रथमपते नमस्तेस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः।